सर्वशिष्यायोधीते सब्रह्मभूयाय कल्पते सर्वकामे सर्वविषयेण बाध्यते महापापात् प्रमुच्यते सायं लीयानो दिवसकृतं पापं नाशयति प्रातर्लीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र लीयानो भवितो भवति धर्मार्थकाममोक्षं च विद्यति इदमधर्मशिष्यमशिष्याय न देयम् यो यदि गोहाद्यासरिः पापीयान् भवति सहस्रावर्तनात् यम् काममधीते मन्दमनेन साधेत अनेन गणपति न विदीक्षति प्रभामी भवति चतुर्ग्रामनश्चपति स विद्यावान् भवति ब्रह्माद्यावरणम् इत्यादि यजति स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यजति सवान्तिसफलमवाप्नोति यस्याजति सर्वल्लभते स सर्वम् लभते अष्टौ ब्राह्मणात् सर्वेन्द्रादित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधौ वाचत्वामन्त्रो भवति महाविघ्नात्र मुच्यते महादोषात्र मुच्यते महापापात्र मुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं भेदा इत्युच्यते ॐ